ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम्। ॐ महागणपतये नमः। अर्थातो रुद्रस्नानार्चनविधिं व्याख्यास्यामः। आदित एव तीर्थे स्नात्वा उदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा ईशानस्य प्रतिकृतिं कृत्वा तस्य दक्षिणा प्रत्यग्देशे तन्मुखस्थित्वा आत्मनि देवता स्थापयेत्। अथ ध्यानम्। अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकशङ्काशं त्रिनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्गाङ्गं नागयज्ञोपवीतिनम् व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राभ्यामन्वितं शूलपाणिनम् ज्वलन्तं पिङ्गलजटाशिखामध्योदधारिणम् अमृतेनापृतं हृष्टमुमादेहार्धधारिणम् दिव्यसिंहासनासीनं दिव्यभोगसमन्वितम् दिव्येवता समायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो जजनमारभेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यो तिष्ठेताम्, कर्णयोरश्विनो तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करो तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु। सर्वे क्रङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु, सर्वान् महाजनान् रक्षन्तु। अग्निर्मे वातिश्रुतः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रुतः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रुतः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रुतः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः श्रोत्रं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रुताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रुता शरीरं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रुताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रुतः बलं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। पर्जन्यो मे मूर्ध्निश्रितः मूर्ध्वा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः। अथैनं गन्धाक्षतपत्रपुष्पधूपदीपनैवेद्यताम्बूलैरभ्यर्च आत्मानं प्रत्याराधयेत्। आराधितो मनुष्यैस्त्वं सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वां मां गृहाण महेश्वर। आत्वा वहन्तु हरयः सचेतदश्वेतैरश्वैः सह केतुमद्भिः वाताजितैर्बलवद्भिर्मनाय वैराय शीघ्रं मम हव्याय शर्वो। त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गौरीमाजसलिलानि चक्षत्ते कपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूविटे सहस्राक्षरा परमे व्योमन् मङ्गलायतनं देवं युवानमतिसुन्दरम् ध्यायेत्कल्पतरोर्मूले सुखासीनं सहोमया।